अन्नपूर्णाय नमः अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ॐ सह नावतु सह नौ पुनक्तु सह वीर्यं कर्वावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ब्रह्मार्पणम् ब्रह्म ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना अहं वैश्वानरो भूत्वा प्राणि प्राणापानसमायुक्तः पचाम्यन्नम् चतुर्विधम् ॐ शान्ति शान्ति शान्तिः वदनि कवळघेता नाम श्रीहरिते सहज हवन होते नाम घेता फुकाचे जीवन करी जीवित्वा अन्न हे पूर्ण ब्रह्म उदर भरण नो हे जाणिजे यज्ञ कर्म कवल घेता नाम घ्या श्री हरी चे सदा होते नाम घेता कैः वित्त्वा अन्नहे पूर्णब्रह्म उदरभरणनो हे दाणिते यज्ञकर्म